व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः चलति। पूर्वदिने चतुरः शसि इति सूत्रस्य व्याख्यानं जायमानमासीत्। अद्य पूर्वं तस्यैव सूत्रस्य अवशिष्टभागस्य विचारः भवति। अनन्तरम् अत्र सावेकाचस्तृतीयादिर्विभक्तिः इति सूत्रस्य व्याख्यानं यथासमयं भवितुमर्हति। पूर्वदिने विचारः सञ्जातः यत् षष् विषये अत्र स्त्रीलिंग शब्दानां प्रतिषेधः कथनीयः, यथा चतस्रः पश्य इत्यादि विषये। तत्र तस्य विषये अत्र विचारः सञ्जातः। अग्रे तावत् विचार विषये तत्र यः चतुरः शसि स्त्रियाम् अप्रतिषेधः इति वार्तिकविशेषः उक्तः आसीत्, तत्र आदिदातनिपातनार्थं तस्य विषये विचारः सञ्जातः। एवमपि अत्र निपातनस्वरः स्वरमपि बाधते, यथा उपदेशभावः अत्र भवति, एवं रूपेण अपि विचारः सञ्जातः। अद्य अग्रे तत्र विशेषविचारः पुनः प्रवर्तते। अत्र वार्तिककारः कथयति विभक्तिस्वरभावश्च हलादिग्रहणात्। विभक्तिस्वरभावः भवति कथं? हलादिग्रहणात्। एतस्य वार्तिकस्य व्याख्यानं कुर्वन् भाष्यकारः कथयति विभक्तिस्वरस्य च भावः सिद्धः। विभक्तिस्वरस्य अत्र भावः अत्र सिद्धः भवति। कथं सिद्धः भवति? हलादिग्रहणात्। यतोहि तत्र हलादिग्रहणं कृतं वर्तते, तेन हलादिग्रहणात् तथा सिद्ध्यति। कुत्र हलादिग्रहणं कृतं वर्तते? षट् चतुर्भ्यो हलादिः इति सूत्रे हलादिग्रहणं यत् करोति सूत्रकारः तद् ज्ञापयति। अत्र निपातनस्वरः विभक्तिस्वरं बाधते, अर्थात् अत्र निपातनात् स्वरः यः भवति आद्युदात्तः स भवति, विभक्तिस्वरं निपातनस्वरः बाधते। प्रश्नः भवति, भवान् कथयति यत् हलादिग्रहणं ज्ञापयति यत् निपातनस्वरः विभक्तिस्वरं बाधते, तर्हि व्यर्थं सत् किमपि ज्ञापकं भवति। अत्र ज्ञापकप्रकारः यः भवता उक्तः, तर्हि ज्ञापकं कथं भवति? कथं हलादिः इति व्यर्थं सत् तद् ज्ञापयति इति प्रश्नः भवति। तद्विषये अत्र वार्तिककारः कथयति आद्युदात्तनिपातने हि हलादिग्रहणानर्थक्यम्। अर्थात् आद्युदात्तनिपातने सति हलादिग्रहणम् अनर्थकं स्यात्। न ह्यनत् हलादिग्रहणं प्रयोजति अन्यतः चतस्रः शब्दात्। तात्पर्यं किमस्ति? अत्र विभक्तिस्वरं प्रबाध्य अत्र आद्युदात्तनिपातनं भवति। अनेन सूत्रेण तत्र
चतुराश्रय श्रियाम अप्रसेदाद्यत्निपातात् इति आद्यत्निपातन विषये उक्तमस्ति। तत्र षट्त्रिचतुर्भ्यो हलादिः यत् एतत् सूत्रं वर्तते, तो एतत् सूत्रं यद्वर्तते तत्र हलादिग्रहणं किमर्थं कृतम् इति तावत् पूर्वं प्रश्नः भवति। एतद् विषये तत्र पूर्वम् एतत् सूत्रस्य अस्माभिः तत्र एतस्य किं तात्पर्यम् इति तावत् अस्माभिः ज्ञातव्यं वर्तते। यत् षट्चतुर्भ्यो हलादिः इत्यस्य सूत्रस्य किं तात्पर्यम्? अत्र एतत् सूत्रं कथयति यत् कथयामि तावत् कथयति यत् षट् शब्दात् त्रिशब्दात् चतुर्शब्दात् एभ्यः परा या हलादिः विभक्ति स उदात्ता भवति। तात्पर्यं किं वर्तते? यत् षड् शब्दात् विहितः यः या हलादिः विभक्ति भिस् भ्यस् भ्यस् सु इति इयं विभक्तिः उदात्ता भवति इति तात्पर्यं वर्तते। हलादिः विभक्ति अत्र हलादिविभक्तेः अत्र उदात्तकथनं यद् वर्तते तस्य कथनस्य कार्यं निपातनादेव सिद्ध्यति। तर्हि अत्र हलादिग्रहणं किमर्थम् एवं रूपेण अत्र प्रश्नः भवति। तथैव अत्र भाष्यकारः वदति आदित्यनिपातने हि सति हलादिग्रहणम् अनर्थकं स्यात् न हि अन्यत् हलादिग्रहणं प्रयोजयति अन्यतः चतस्त्रिशब्दात्। चतशब्दं विहाय कस्मादपि अन्यद् हलादिग्रहणं न प्रयोजयति इति अत्र प्रयोजयति इति एवं रूपेण प्रतिपादितम्। तर्हि कथं न प्रयोजयति? तदुच्यते षट्संज्ञा तावन्न प्रयोजयन्ति। येषां षट्संज्ञा वर्तते तत्रापि तावत् हलादिग्रहणं न प्रयोजयन्ति। किं कारणं? बहुवचन विषयत्वात्। सर्वत्र बहुवचन विषये एव तस्य प्रयोगः भवति। तेन द्विवचनैकवचने अत्र प्रयोगाः एव न सन्ति। जसि शसि अत्र आकारः लुप्येते, अन्याः सर्वाः हलादयः विभक्तयः। जशसि इत्यनयोः लुक् भवति जससोः अत्र जसि शसि चातो लुप्येते, एतयोः अकारः लुप्येते अकारौ, तेन अत्र न कश्चन स्वर व्यवस्था भवितुमर्हति। अन्याः सर्वाः विभक्तयः हलादयः भवन्ति। त्रिशब्दश्चापि न प्रयोजयन्ति। यद्यपि आम विभक्तिः वर्तते तथापि सुडागमे सति तस्यापि हलादित्वं सिद्ध्यति इति कृत्वा अत्र अन्याः सर्वाः हलादयः विभक्तः इत्युक्तं वर्तते। त्रिशब्दश्चापि न प्रयोजयन्ति। किं कारणं? तत्रापि बहुवचन विषयत्वात्। तेन द्विवचनैकवचनेन स्तः असर्वनाम स्थानम् इति वचनात् जसि न भविष्यति। शशि तावत् एकादेश उदात्तेन उदात्तः तत्र स्वयमेव उदात्तः स्यात्। तर्हि किमर्थमत्र वर्तते? अन्याः सर्वाः हलादयो विभक्तयः तिसृशब्दोऽपि न प्रयोजयन्ति। किं कारणं? बहुवचन विषयत्वात्। तेन द्विवचनैकवचनेन स्तः असर्वनाम स्थानम् इति वचनात् जसि न भवितव्यम्। शशिता उदात्तेनो हलपूर्वात् इत्यनेन तत्र स्वयमेव उदात्तस्य। अन्याः सर्वाः हलादयः विभक्तयः चतुष्शब्दाश्चापि न प्रयोजयन्ति। किं कारणं? बहुवचन विषयत्वात्। तेन द्विवचनैकवचनेन स्तः
असर्वनावस्थानम् इति वचनात् जसि न भवितव्यम् शसि भवितव्यं तर्हि चतुरः शशि इति सूत्रं वर्तते। यः तत्र उदात्तत्वं विदधाति शस् विषये। अन्याः सर्वाः हलादयः विभक्तयः सन्ति तत्र किमपि कार्यं न जायते। तो तत्र चतस्री शब्दात् एकस्मात् असर्वनाम स्थानम अजादिः विभक्तिः अस्ति। यदि चात्र निपातन स्वरः स्यात् हलादिग्रहणम् अनर्थकं स्यात्। एतदर्थम् अत्र हलादिग्रहणम् अत्र कृतं वर्तते इति तावत् एवं रूपेण एतस्य तात्पर्यम् अत्र उक्तवान् भाष्यकारः। अत्र तत्र चतस्री शब्दात् एकस्मात् शस् असर्वनावस्थानम् अजादि विभक्तिरस्ति इति यद् भाष्यकारः कथितवान् तद्विषये अत्र कैयटः कथयति। यदि च निपातन स्वरेण विभक्ति स्वरः बाध्येत तदा हलादिग्रहणम् अनर्थकं स्यात्। चतस्रः पश्य इत्यत्र निपातन स्वरेणैव बाधितत्वाद् विभक्ति स्वरस्य अप्रसंगात् किन्तन्निवृत्त्यर्थेन हलादिग्रहणेन तत्क्रियमाण विभक्ति स्वरस्य बलीयस्त्वं ज्ञापयति इति चतस्रीणाम् इत्यत्र विभक्ति स्वरसिद्धि भवति इति तात्पर्यम्। तदेव अत्र भाष्यकारः कथयति निपातन स्वरः विभक्ति स्वरं बाधते इति ज्ञापयति। तो एवं अत्र हलादिग्रहणं व्यर्थं सत् अत्र ज्ञापयति यत् अत्र निपातन स्वरं विभक्ति स्वरं बाधेत। एतदर्थम् अत्र हलादि षट्शतुर्यो हलादि सूत्रे हलादिग्रहणम् अत्र कृतं वर्तते। तो एवं एतस्य समाधानम् अत्र कृतं वर्तते। भाष्यकारः एतत् सर्वं यत् विवेचनं वर्तते पूर्वपक्षत्वेन तद्विषये सिद्धान्तपक्षम् आश्रित्य वदति। नैव वा पुनरत्र शसि स्वरः प्राप्नोति। अत्र शसि परेऽपि स्वरः न प्राप्नोति। किं कारणम्? यणादेशे कृते शशः पूर्व उदात्तभावी नास्ति इति कृत्वा यणादेशः यदा भवति चतस्री शस् इति वर्तते। शस् घटकस्य शकारस्य लोपे चतस्री अस् अत्र यण् चतस्रस् इति भवति। तो अत्र यणादेशे कृते पूर्व उदात्तभावी नास्ति। पूर्व उदात्तभावी नास्ति अतः अत्र दोषः न स्यात्। अत्र यणादेशे कृते अत्र अचिरारित इत्यनेन स्वरात् पूर्वं परत्वात् इत्यस्य तात्पर्यं जायते। तो एवं पुनः प्रश्नः भवति अवशिष्टस्य तर्हि प्राप्नोति। उच्यते ऋकारेण व्यवहितत्वात् न भवितव्यम्। यणादेशे कृते नास्ति व्यवधानम्। स्थानिवत् चेदुच्यते स्थानिद्वा व्यवधानं भवितुमर्हति। तदा उच्यते प्रतिषिध्यते तत्र स्थानिद्भावः। अर्थात अत्र स्थानिद्भावः केन सूत्रेण स्यात्? अचः परस्मिन् पूर्वविधौ इति सूत्रेण। तस्य च निषेधः भवति। केन? न पदादिर्वचन वरे यद्लोप स्वर सवारणानुस्वार दीर्घजश्चर विधिषु अत्र स्वर विधि वर्तते। तो स्वर विधिं प्रति स्थानिद्भावस्य निषेधः भवति न पदान्त इति सूत्रेण। उच्यते नैषोऽपि प्रतिषेधः। अयं प्रतिषेधोऽपि न भवितुमर्हति। कथम्? उक्तमेतत् प्रतिषेधे स्वर दीर्घ यलोपेषु लोपाजादेशो न स्थानिवत्। अर्थात स्वर विषये दीर्घ विषये यलोप विषये अत्र लोपाजादेशः लोप रूपः यः आजादेशः सः स्थानिवत्वं न प्राप्नोति इति प्रतिपाद्यते। तो एवं रीत्या अत्र एतत् निश्चितं भवति यत् हलादिग्रहणम् अत्र व्यर्थं नास्ति। तत् शस् इत्यादौ तत्र तत् आवश्यकमेव स्वीक्रियते। एवं रूपेण एतत् सूत्रस्य विवेचनं सम्यक्तया भगवता भाष्यकारेण विहितम्। अग्रे तावत् सूत्रं वर्तते सावेकाचस्तृतीयादिर्विभक्तिः। किम एतस्य सूत्रस्य तात्पर्यम् इति विषये तावत् अत्र काशिकाकारः वदति। सः कथयति
सावेकाचस्तृतीयादिर्विभक्ति इति सूत्रे सौ इति यः शब्दः सः कस्य वाचकः इति पूर्वं प्रश्नः भवति। तत्र उच्यते यतो हि सौ इति अत्र रूपं सु इति प्रथमैकवचनस्यापि भवितुमर्हति। एवं सुप् इत्यत्र सु एव अवशिष्यते तर्हि सप्तम्येकवचनस्यापि सौ इति रूपं भवितुमर्हति। तर्हि सौ इत्यनेन कस्य ग्रहणं प्रथमैकवचनस्य सप्तम्येकवचनस्य वा इति प्रश्नः जागर्ति। तत्र काशिकाकारः वदति सौ इति सप्तमी बहुवचनस्य सुशब्दस्य ग्रहणं। सौ इति पदेन सप्तमी बहुवचनस्य सुशब्दस्य अत्र ग्रहणं भवति। तत्र सौ यः एकाच अर्थात् सुप् विभक्तौ परे यः एकाच वर्तते तस्मात् परः या तृतीयादिर्विभक्ति स उदात्ता भवति इति। यथा वाचा वाक् शब्दः वर्तते, वच् इति शब्दः उच्यते इति वाक्। अत्र वाच शब्दात् यदा टा विभक्तिः भवति वाच टा इति जायते। टकार घटकस्य टकारस्य टा इत्यत्र टकारस्य संज्ञालोपे सति वाच अ इत्यवस्थायाम् अत्र किं जायते? तृतीयादिर्विभक्ति अत्र वर्तते। अत्र आ इति टा इति तो तस्मिन् परे अत्र एकाच यः वर्तते वाक् तस्मात् परा या टा इति विभक्तिः आ इति सा उदात्ता भवति अनेन सूत्रेण। यतो हि वाच शब्दः अत्र सप्तमी बहुवचने वाक्षु इत्यत्र एकाची भवति, अतः अत्र दोषः नास्ति। एवं वाग्भ्यां वाग्भिः वाग्भ्यः एते सर्वेपि उदात्ताः भवन्ति। एवं याता याद्भ्यां याद्भिः अत्र यात् इति शब्दः वर्तते। यात् इति अत्र यात् इति कथम्? अत्र तद्विषये अत्र विचारणीयमस्ति। यतो हि अत्र यात् इत्यनेन अत्र यात् इति शब्दः यात् पात् पातेर अत्र यात् इत्र या प्रापणे धातुः अत्र शत्रि प्रत्ययः एवं पा धातुः शत्रि प्रत्ययः तेन यात् इति भवति। कथं? या प्रापणे धातोः अत्र शत्रि प्रत्ययः या शत्रि इति भवति। शकार घटकस्य सकारस्य इति संज्ञायां लोपे या अत् इत्यवस्थायाम् अत्र षित्वात् शतः अत्र कर्तरिशब्देन शप् प्रत्ययः भवति। तस्य च अधिप्रतिभ्यः शपः इत्यनेन लोपे सति या अत् इति जायते सवर्ण दीर्घे कृते सति यात् इति भवति। तो एवं यात् इति एतस्य स्वरूपं वर्तते। तत्र यात् यातौ यातः यातं यातौ यातः याता इति टा विभक्तो रूपं वर्तते। अनेन तत्र टा तत्र टा इति अवशिष्टा आ स उदात्ता भवति सावेकाच स्त्रियाद्विभक्ति इत्यनेन। तो एवं एतानि उदाहरणानि अत्र दत्तानि। सौ इति किम्? अत्र राज्ञा राज्ञे अत्र राजन् शब्दः एकाच न भवति। तस्मात् हेतु राजन् इति रूपं तत्र क्षम्यतां राजसु इति रूपं जायते। अत्र द्यच्कम् एतत् शब्दस्वरूपं वर्तते, अतः अत्र न भवति। एवमेव अत्र एकाच इति उक्तम्। एकाच इति कथम् उक्तं? या एकाच भवति। अत्र हरि इति शब्दः एकाच नास्ति, अतः हरि शब्दः गिरिशब्दः हरिणा गिरिणा राजसु अत्र न भवति।
तृतीयादि विभक्ति कथम कथिता वर्तते वाचौ वाचा अत्र द्वितीया विभक्ति वर्तते प्रथमा विभक्ति वर्तते प्रथमा विभक्तौ अपि वाचौ वाचा इति भवति द्वितीया विभक्तौ अपि वाचौ वाचा इति भवति विभक्तिरीति कथम उच्यते विभक्तिरेव स्यात् अत्र वाक्तरा वाक्तमा अत्र वाक् शब्दात् तरप् प्रत्ययः तमप् प्रत्ययः तरप् तमप् प्रत्यययोः अत्र विभक्ति संज्ञा न भवति इति कृत्वा तत् कथनं वर्तते सप्तमी बहुवचनस्य ग्रहणात् इह न भवति त्वया त्वयि यद्यपि अत्र त्व शब्दः अत्र एकाच भवति किन्तु सप्तमी बहुवचन एकाच न भवति युष्मत्सु अस्मत्सु इति जायते रूपं द्व्यचकं स्वरूपं तस्य भवति अतः अत्र न जायते तो एवं रूपेण काशिका ग्रन्थे तस्य सूत्रस्य शोभनः विचारः विहितः अधुना वयं भाष्य दृष्ट्या विचारयामः भाष्ये कीदृशः विचारः एतस्य सूत्रस्य विषये विद्यते अत्र भाष्यकारः कथयति साविति किमिदं प्रथमैकवचनस्य ग्रहणम् आहुषित सप्तमी बहुवचनस्य स एव प्रश्नः यः अस्माभिः पूर्वम् उत्थापितः यत् प्रथमैकवचनस्य अत्र ग्रहणं भवतु आहुषित सप्तमी बहुवचनस्य संदेहः कथम् उत्पद्यते कुतः संदेहः समानो निर्देशः अर्थात सु इत्येकवचनस्यापि सप्तमी एकवचने सौ इति रूपं भवति तथैव सुप् इति प्रत्ययस्यापि यतोहि सु इत्येव अवशिष्यते तस्यापि सौ इति रूपं भवति तो समान निर्देशः सप्तम एकवचने उभयोः वर्तते तेन अयं प्रश्नः उदेति उक्तं सप्तमी बहुवचनस्य ग्रहणं कथं ज्ञायते यत् सप्तमी बहुवचनस्य ग्रहणं भवति तदा उच्यते यदयं न गोष्वान् साववर्ण इति गोषुणोः प्रतिषेधं शास्ति अत्र एतत् सूत्रं वर्तते एतत् सूत्रं किं करोति इति विषये भाष्यकारः स्वयमेव कथयति न गोष्वान् साववर्णः अत्र गोषुणोः प्रतिषेधं शास्ति यत् अनयोः कार्यं न भवति इत्यर्थः इति एवं रूपेण अत्र विचारः जायते अत्र अग्रेपि एतद् विषये उच्यते तावत् तत्र उच्यते नगोष्वान् साववर्ण राडं क्रुं कृद्भ्यः इति सूत्रस्य सम्पूर्णं स्वरूपं वर्तते एतत् सूत्रं कथयति गो श्वन् अत्र एवं यह सौ अवर्णः स्वीति विषये सौ प्रथमैकवचने यह अवर्णान्तः तेभ्यः आं क्रुं कृद्भ्यः एतेषां समेषाम् अत्र उदात्तस्य निषेधः भवति अत्र सौ अवर्ण इति विषये यः प्रथमैकवचने अवर्णः भवति तदन्तः तत्र निषेधः भवति अनेन एवं ज्ञायते यत् अत्र सप्तमी बहुवचनस्यैव अत्र ग्रहणं वर्तते न तु अत्र प्रथमैकवचनस्य यदि प्रथमैकवचनस्य ग्रहणं स्यात् गोषुणोः प्रतिषेधवचनम् अनर्थकं स्यात्
अग्रे तावत् चेत् ननु च अर्थसिद्धिरेव एषा एषा तु अर्थसिद्धिरेव उच्यते अनुगृहीताः स्म यही अस्माभिः प्रथनैकवचनम् आख्याय घोषणो प्रतिषेधो वाच्यः स च न वक्तव्यः भवति अर्थात यही अस्माभिः प्रथनैकवचनम् आस्थाय घोषणो प्रतिषेधो वक्तव्यः इति अत्र तत्र वचनम् अत्र कथितं वर्तते तद्वचनम् अत्र न वक्तव्यं भवति कथं भवेत् प्रतिषेधो न वक्तव्यः अत्र प्रतिषेधो न वक्तव्यः भवेत् अर्थात् कार्यं स्यात् प्रतिषेधो न वक्तव्यः तदा उच्यते दोषाः तु भवन्ति तदा उच्यते के दोषाः सन्ति तत्र मुख्यः दोषः कः वर्तते उच्यते स्विना खिना अत्र उदात्तत्वं न प्राप्नोति स्विना खिना अत्र उदात्तत्वं न प्राप्नुयात् प्रश्नः भवति स्वीखुनौ न स्तः स्वीति शब्दः खिन् इति शब्दः अस्त्येव नहीं कथं भवान् कथयति तत्स्वरूपं तस्य नास्ति उच्यते एकाक्षरात् कृतो जाते सप्तम्यां चनतौ स्मृतौ अर्थात श्वशान खवान इत्येव भवितव्यं तस्य स्वरूपम् इदं तर्हि अत्र याद्भां याद्भिः इति न सिद्ध्यति तस्मात् सप्तमी बहुवचनस्य ग्रहणं करणीयम् इत्येवम् अत्र तात्पर्यं भाष्यकारः अत्र कथितवान् अत्रत्यः कैयटो ग्रन्थोऽपि अधिकः वर्तते विचारणीयश्च तत्र तावत् कैयट ग्रन्थः अत्र अस्माभिः विचार्यते कैयटः अत्र किं प्रतिपादयति इति कैयटः कथयति साविति किमिति इति प्रतीकमादाय पूर्वं कथयति यदि शास्त्रीयं मुख्यं गृह्यते तदा प्राथम्यात् प्रथमैकवचनस्यैव ग्रहणेन भाव्यम् यदि शास्त्रीयं तत्र सुरूपं गृह्यते सु इति रूपं तदा तु प्राथम्यात् प्रथमैकवचनस्य ग्रहणेन भाव्यम् यतोहि तस्यैव सु इति रूपं वर्तते अथ प्रायोगिकं ततः सप्तमी यथा प्रायोगिकं गृह्यते तो प्रयोगे तो सु इति केवलं सप्तमी बहुवचनस्यैव स्वरूपं भवति तद्धि प्रयोगे सुरूपं श्रूयते प्रथमैकवचनं तु विकृतरूपं प्रयोगे न सुरूपम् इति संशयमानः अत्र कथयति यदयं न गोष्वान् साववर्ण इति गोषुणोः प्रतिषेधं शास्ति तद्विषये अत्र एवं विज्ञातवान् गोषु श्वसु इति सप्तमी बहुवचनस्य एकाच्त्वं तत्र वर्तते गोभ्यां शभ्याम् इत्यादि विभक्ते प्राप्तम् उदात्तत्वं प्रतिषिध्यते प्रथमैकवचने ग्रहणे तु प्राप्त्यभावात् प्रतिषेधः अत्र अनर्थकः स्यात् अतः प्रथमैकवचने हि यदेकाच्छब्दरूपं गौः इति औकारान्तं श्व इति आकारान्तं न च तस्मात् तृतीया विभक्तिः परा संभवति प्राप्त्यभावात् यदा प्रातिरेणापि प्रतिषेधः कथम् एवं रूपेण अत्र कैयटः प्रतिपादयति अग्रे च कथयति प्रकृतिग्रहणे हि विकृतेर्ग्रहणं भवति प्रकृतिग्रहणे विकृतेः ग्रहणं भवति कथं स्थानिकभावात् किन्तु विकृतिग्रहणे प्रकृतेः ग्रहणं न भवति अग्रे तावत् यद् भाष्यकारः कथयति अनुगृहीताः स्मः ननु चार्थसिद्धिरेवैषा अनुगृहीताः स्मः तात्पर्यं किमेतस्य प्रतिषेधमन्तरणेन इष्टस्य अर्थसिद्धत्वात् तथात् प्रतिषेधं विना इष्टस्य अर्थस्य सिद्धत्वात् पुरुषप्रयत्नः व्यर्थः इति वक्तुं शक्यते तदा उच्यते अत्रैव स्विनेति प्रथमैकवचने स्वी इति शब्दात् विकृत प्रयोगात् तृतीयादौ विभक्तौ तत्र स्विना इति रूपं भवति तृतीयादौ प्रकृति रूपस्य श्रवणात् विकृत्या प्रकृतेः अत्र ग्रहणं न भवति इत्यर्थः सप्तमी बहुवचने तु
स्त्रीषु इति स्वीषु इति भवति प्रकृति रूपस्य प्रयोगात् स्वर विधौ न लोपस्य असिद्धत्वात् तस्यैव च तृतीयादौ प्रयोगात् सिद्ध्यति अत्र अन्तोदात्तत्वम् इत्येवं प्रतिपादितम्। अग्रे यावत् याद्भ्याम् इति यत् उक्तं तस्य किं तात्पर्यं वर्तते? सप्तमी बहुवचने यात्सु इति यदेकास् तत एव तृतीयादिः अत्र सिद्ध्यति अन्तोदात्तत्वम् अन्यथा न स्यात्। प्रथमैकवचने यान् इति यद् रूपं तद्रूपं न तस्मात् तृतीयादि रीति उदात्तत्वं न प्राप्नोति। तत्र उच्यते न च तन्मध्यपतितत्वात् नुमः भेदकत्वाभावः विशिष्टरूप शब्द विषयत्वात् तन्मध्यपतितन् परिहासया तस्य ग्रहणं भवितुमर्हति। तो एवं एतस्य विषये अत्र वदति कैयटः कथयति यत् न च तन्मध्यपतितान् नुमो भेदकत्वाभावः कथं विशिष्ट रूप शब्द विषयत्वात् तन्मध्यपतितन्यायेन तस्य ग्रहणस्य सत्त्वात् तथा च नेदमदसोरपोः इति तथा भूतम् एव अस्य ज्ञापकम् अन्ये तु अन्य देशे अशम उदाहरन्ति येभ्यः एभिः इति। सप्तमी बहुवचने तावत् एषु इत्यशादेशे कृते भवत्येव एकाच्। प्रथमैकवचने अयम् इत्येकाच् न भवति इति प्रसंग तत्र स्वराप्रसंगः क्षमता। प्रथमैकवचने अयम् इत्येकाच् न भवति इति स्वरस्य अत्र प्रसंगः न भवति। उडिदम् इत्यत्र अन्तोदात्ताधिकारात् अत्र अशादेशस्य अनुदात्तत्वेन न अनेन स्वरस विधानं भवति। एवं रीत्या अत्र एतस्य व्याख्यानम् अत्र जातम्। अग्रे तावत् उच्यते अत्रैव सावेकाच उदात्तत्वे त्वन्मदोः प्रतिषेधः इति वार्तिकं वर्तते। एतस्य विषये अत्र भाष्यकारः व्याख्यां कुर्वन् कथयति सावेकाच उदात्तत्वे त्वन्मदोः प्रतिषेधो वक्तव्यः। अर्थात् सावेकाच तृतीयादि विभक्ति सूत्रेण यदा अत्र एकाचः यः विभक्तिः अत्र आयाति तस्य उदात्तत्वे त्वन्मदोः प्रतिषेधो वक्तव्यः। तत् शब्दस्य अर्थात त्व इत्यत्र मत इत्यत्र अत्र प्रतिषेधः वक्तव्यः। तेन त्वया मया अत्र तृतीयादि विभक्तिः अत्र किं भवति? उदात्ता न भवति। प्रदीपकारः अत्र कथयति सौ यत् दृष्टं तस्मात् एकाचः परः तृतीयादि उदात्ता भवति इति सूत्रार्थाश्रयेण प्रतिषेधः उच्यते। तो तृतीयादौ एकास्त्वम् आश्रयते जय श्री राम न तो सौ अर्थात तृतीयादौ एकास्त्वम् आश्रयते सुविषये एकात्वम् अत्र नास्ति तात्पर्यम्। इत्थम् एतस्यापि वार्तिकग्रन्थस्य व्याख्यानं भगवता भाष्यकारेण अथ च कैयटेन विहितम्। अग्रे तावद् वार्तिकं वर्तते सिद्धं तु यस्मात् तृतीयादिः तस्याभावात् सौ अर्थात् सिद्धभेद कथं यस्मात् तृतीयादिर्न तत् सौ अस्ति तत् सौ तृतीयादि विभक्तिर्नास्ति यद्यपि सत् सौ नास्ति सौ अर्थात सौ इति परे यन्नास्ति इत्यादि। तो एवं अत्र प्रश्नः जायते उच्यते सिद्धमैतत् कथं यस्मादत्र तृतीयादि न तत् सौ अस्ति
यद्यपि तत् सौ नास्ति किन्तु प्रकृति तस्य सौ अस्ति। तेन प्रकृतेस्त्वनेकाच्त्वात् यद्यपि तस्य प्रकृतिः अस्ति किन्तु सा सौ विषये अनेकाच्च वर्तते। तस्य अत्र कार्यं जायते। एवं रीत्या एतस्य सूत्रस्य अत्र सम्पद्यते तावत् व्याख्यानम्। अग्रे तावत् सूत्रं भवति अन्तोदात्ता दुत्तरपदादन्यतरस्यामनित्यसमासे इति सूत्रं वर्तते। एतस्य सूत्रस्य व्याख्यानं काशिकाकारः करोति यत् एकाचः इति वर्तते, अर्थात् सावेकाचः तृतीयादि विभक्ति इति सूत्रात् एकाचः इत्यस्य अनुवृत्तिर्भवति। एवं तृतीयादि विभक्ति इत्यस्यापि अनुवृत्तिर्भवति। तात्पर्यम् एकाचः तृतीयादि विभक्ति इति सर्वं सूत्रम् अनुवर्तते सौ इति पदं विहाय। नित्य शब्दः स्वर्यते। स्वरिते इत्यर्थः इत्यस्य तात्पर्यं किं वर्तते? अन्यस्मात् सूत्रात् यत्र नित्य इति शब्दः कथितः वर्तते ततः स्वरितत्व प्रतिज्ञाबलात् तस्य अनुवृत्तिः एतस्मिन् सूत्रे क्रियते इत्यर्थः। इति अत्र नित्यकथनस्य आवश्यकता किं तादृशं प्रयोजनम् अत्र दत्तं वर्तते। फलतः अत्र किं जायते? जय श्री राम। तो अत्र नित्याधिकार विहितः समासः पर्युदस्यते। नित्याधिकार विहितः यः समासः तस्य निषेधः भवति। नित्य समासात् अन्यत्र अनित्य समासे यदुत्तरपदम् अन्तोदात्तम् एकाच्च तस्मात् परा तृतीयादि विभक्तिः अन्यतरस्याम् उदात्ता भवति इति एतत् सूत्रस्य अर्थः भवति। यथा परमवाचा परमवाचे परमत्वचा परमत्वचे एवं स्वरूप विषय यदा विभक्ति उदात्ता न भवति तदा समासान्तोदात्तत्वमेव अत्र जायते। तो एवं एतत् सूत्रस्य विषये विचारः अत्र प्रवर्तते। अग्रे तावत् काशिकाकारः अत्र वदति यत्र अन्तोदात्तात् इति यत् पदं वर्तते तस्य किं तात्पर्यं वर्तते? उच्यते अवाचा सुवाचा। अत्र अन्तोदात्तत्वं नास्ति। क्षम्यताम्, अत्र अन्तोदात्तात् इति किं? अवाचा सुवाचा। अत्र अन्तोदात्तता नास्ति। तत्पुरुषोऽयं तत्पुरुषे तुल्यार्थ तृतीया सप्तम मानाभ्य इति सूत्रेण पूर्वप्रकृतिस्वर भवति। अतः अत्र अन्तोदात्तत्वं भवति। उत्तरपदग्रहणम् एकास्त्वेन उत्तरपदं विशेषयितुम्। अत्र उत्तरपदग्रहणम् एकास्त्वेन एकाच् यद् उत्तरपदं तद्विषये तत्र भवति। अन्यथा हि समास विशेषणम् एतस्यात्। तत्र शुना ऊर्क इति सोर्जाभ्याम् इत्यत्रैव अयं विधि स्यात्, अन्यत्र न भवति। अनित्य समासे इति किम्? अग्निचिता सोमसुता अत्र उपपदमतिम् इत्ययम् अत्र नित्याधिकारे समासो विधीयते। तत्र गतिकारकोपपदात् कृत् इति सूत्रेण अत्र उत्तरपदे प्रकृतिस्वरेण चित् शब्दः अत्र उदात्तः भवति। यस्तु विग्रह भावेन नित्य समासः, यतोहि तत्र उक्तम् अस्ति यत अविग्रह अस्वपद विग्रहो वा नित्य समासः। अत्र विग्रह भावेन नित्य समासः तत्र भवति इति कश्चन कथितवान्। तेन भवत्येव विकल्पः अवाचा ब्राह्मणेन सुवाचा ब्राह्मणेन इति। तदा उच्यते बहुव्रीहो नैंसुभ्याम् इत्यनेन सूत्रेण उत्तरपदम् अन्तोदात्तं भवति। एवं रीत्या एतत् सूत्रस्य विषये काशिका ग्रन्थे उक्तमस्ति। समयाभावात् अद्य भाष्यग्रन्थः एतस्य नोच्यते। श्वः एतद्विषये पुनः वयं विचारं कर्ता स्मः। अधुना अद्य विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।